ిల్వ అష్టోత్తర శతనామ స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రమణ్యం కలవలపల్లి తొమ్మిదవ భాగం త్రాపిలభం మేభో వాసరే ప్రదోషకాళ పూజర్పణం तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं महादानम् एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्वर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् तुलसी तुलसीबिल्व निर्गुण्डे <coughs> जिम्बिरामलकं तथा पञ्चबिल्ब्वमिति ख्यातम् एकबिल्वं शिवार्पणम् अखण्डबिल्बपत्रैश्च पूजये नन्दिकेश्वरं मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम् लङ्कृता शता वृत्ता कन्याकोटिसहस्रकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणम् एकपिं शिवार्पणं दञ्चस्वकोटिदानानि अश्वमेधसहस्रकम् स वत्सधेनुदानानि एकबिल्वं शिवार्पणं चतुर्वेदसहस्राणि भारतादिपुराणकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणं सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकम् तुलाभागं शतावर्तम् एकबिल्वं शिवार्पणम् अष्टोत्तरशतं बिल्वं <coughs> यो अर्चये लिङ्गमस्तके अथर्वोक्तं वदेद्यस्तु एकबिल्वं शिवार्पणम् काशी क्षेत्र निवास काल भैरव दर्शन अघोर पाप संहारम एक बिल्व शिवापण अष्टोत्तर शत श्लोक स्त्रोत्राज पूजे त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणं दन्तिकोटिसहस्राणां भूः हिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम् <coughs> पुत्रपौत्रादिकं भोगं भुक्त्वा च अत्र यथेप्सितम् अन्ते च शिवसायुज्यम् एकबिल्वं शिवार्पणं विप्रकोटिसहस्राणां वित्तदानाश्च यत्फलम् तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम् त्वन्नाम सङ्कीर्तनं तत्त्वं तव पादाम्बूयिबेत् जीवन्मुक्तो भवेत् नित्यम् एकबिल्ब्वं शिवा एकबिल्वं शिवार्पणम् <coughs> अनेकदानफलदम् अनन्तसुकृतादिकं तीर्थयात्राखिलपुण्यम् एकबिल्बं सिवार्पणं त्वम् मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्बं सिवार्पणम् उमया सहितं देवम् सवाहनगणं शिवम् भस्मानुलिप्तसर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामसहस्राणि विप्राणां शतकोटिकम् यज्ञकोटिसहस्राणि एक एकबिल्वं शिवार्पणम् अज्ञानेन कृतं पापं ज्ञानेनापि कृतं च यत् तत्सर्वं नाशमायात् एकबिल्वं शिवार्पणम् एकैक एक बिल्वपत्रेण कोटियज्ञफलं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् अमृतोद्भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघातात् कण्टकेभ्यो हि मानवाः एककाले पठे नित्यं सर्वशत्रुनिवारणं द्विकाले च पठे नित्यं मनोरथफलप्रदम् त्रिकाले च पठे नित्यम् आयुर्वध्यो अचिरात् कार्यसिद्धिं च लभते नात्र संशयः एककालम् द्विकालम् वा त्रिकालम् यः पठेन्नरः लक्ष्मीप्राप्तिः शिवा वासः शिवेन सह मोदते कोटिजन्मकृतं पापम् अर्चनेन विनश्यति सप्तजन्मकृतं पापं श्रवणेन विनश्यति जन्मान्तरकृतं पापं पठनेन विनश्यति दिवारात्रकृतं पापं दर्शनेन विनश्यति क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति पुस्तकं धारये देहि आरोग्यं भयनाशनम् एमाम् अनन्यसरिणाः सततं वरेण्यं सम्पूजयन्ति बिल्वपत्रैः ते निर्गुणापि गुणं बुधयो भवन्ति विन्दन्ति भक्तिमनुभुक्तसमस्तभोगाः इति बिल्वा अष्टोत्तरशतनामस्तोत्रं सम्पूर्ण